प्रवरधा विषय प्रवालः अधश्च मूलाननुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्पेह तथोपलभ्यते नन्तो न चार्ति न च सम्प्रतिष्ठा अस्पत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन छित्त्वा तथा पदं तत्परिमागितव्यं यस्मिन् गता नानिवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसुता पुराणी निर्माणमोहजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञै गच्छन्ति मूढा पदमङ्मयं तत् तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामं परमं मम ममैवांशो जीवलोके जीवभूतः सनातन मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्छ्वा पृच्छ्वात्मतिस्परः गृहेत्वैतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनः।